हरि ओं श्रीगुरुभ्यो नमः. श्री सीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रस्वामिने नमः. श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डं त्रयोदशसर्गः. मारुतिनिर्वेदः. विमानात्तु सुसङ्क्रम्य प्राकारं हरियूथपः हनुमान् वेगवानासीत् यथा विद्युद्घनान्तरे. सम्परिक्रम्य हनुमान् रावणस्य निवेशनात् अदृष्ट्वा जानकीं सीताम् अब्रवीद्वचनं कपिः. भूयिष्ठं लोडिता लङ्का रामस्य चरदा प्रियं न हि पश्यामि वैदेहीं सीतां सर्वाङ्गशोभनाम्. पल्वलानि तडागानि सरांसि सरिदस्तथा नद्योऽनुपवनान्ताश्च दुर्गाश्च धरणीधराः लोलिता वसुधा सर्वा न तु पश्यामि जानकीम्. इह सम्पादिना सीता रावणस्य निवेशने आख्याता गृद्धराजेन न च पश्यामि तामहं. किं नु सीताद वैदेही मैथिली जनकात्मजा उपतिष्ठेद विवशा रावणं दुष्टचारिणं. क्षिप्रमुत्पततो मन्ये सीतामादाय राक्षसः बिभ्यतो रामबाणानाम् अन्तरा पतिता भवेत्. अथवा ह्रियमाणाय पति सिद्धनिषेविदे मन्ये पतितमार्याय हृदयं प्रेक्ष्य सागरं. रावणस्योरुवेगेन भुजाभ्यां पीडितेन च तया मन्ये विशालाक्ष्या त्यक्तं जीवितमार्यया. उपर्युपरिवा नूनं सागरं क्रमदस्तथा विवेष्टमाना पतिता समुद्रे जनकात्मजा. अहो क्षुद्रेण वानेन रक्षन्ती शीलमात्मनः अबन्धुर्भक्षिता सीता रावणेन तपस्विनी. अथवा राक्षसेन्द्रस्य पत्नीभिरसिते क्षणा अदुष्टा दुष्टभावाभिर्भक्षिता सा भविष्यति. सम्पूर्णचन्द्रप्रतिमं पद्मपत्रनिभेक्षणं रामस्य ध्यायति वक्त्रं पञ्चत्वं कृपणागता. हा रामलक्ष्मणेत्येवं हा अयोध्ये चेति मैथिली विलप्य बहुवैदेही न्यस्तदेहा भविष्यति. अथवा निहिता मन्ये रावणस्य निवेशने नूनं लालप्यते सीता पञ्चरस्तेव शारिका. जनकस्य कुले जाता रामपत्नी यशस्विनी कथमुत्पलपत्राक्षी रावणस्य वशं व्रजेत्. विनष्टा वा प्रनष्टा वा मृता वा जनकात्मजा रामस्य प्रियभार्यस्य न निवेदयितुं क्षमं. निवेद्यमाने दोषः स्याद्दोषा स्यादनिवेदने कथं नु खलु कर्तव्यं विषमं प्रतिभाति मे. अस्मिन्नेवं गते कार्ये प्राप्तकालं क्षमं च किं भवेदिति मयं भूयो हनुमान् प्रव्यचारयत्. यदि सीतामदृष्ट्वाहं वानरेन्द्रपुरीमितः गमिष्यामि ततः को मे पुरुषार्थो भविष्यति. ममेदं लङ्घनं व्यर्थं सागरस्य भविष्यति. प्रवेशश्चैव लङ्काया राक्षसानां च दर्शनं. किं मां वक्ष्यति सुग्रीवो हरयो वा समागताः. किष्किन्धां समनुप्राप्तो तौ वा दशरथात्मजो दत्त्वा तु यदि काकुत्स्थं वक्ष्यामि परमप्रियं. न दृष्टेति मया सीता ततस्त्यक्ष्यति जीवितं. परुषं दारुणं क्रूरं तीक्ष्णमिन्द्रियतापनं सीतानिमित्तं दुर्वाक्यं श्रुत्वा स न भविष्यति. तं तु कृच्छ्रगदं दृष्ट्वा पञ्चत्वगतमानसं भृशानुरक्तो मेधावी न भविष्यति लक्ष्मणः. विनष्टो भ्रातरो श्रुत्वा भरतो विमरिष्यति. भरं च मृतं दृष्ट्वा शत्रुघ्नेनोऽभिमरिष्यति. पुत्रान् मृदान् समीक्ष्याधा न भविष्यन्ति मातरः. कौसल्या च सुमित्रा च कैकेयी च संशयः
कृतज्ञसत्यसन्धश्च सुग्रीवा प्लवगादिभः रामं तथागतं दृष्ट्वा ततस्त्यज्यति जीवितं दुर्मना व्यथिता दीना निरानन्दा तपस्विनी पीडिता भर्तृशोकेन रुमा त्यज्यति जीवितं वालिजेन तु दुःखेन पीडिता शोककर्षिता पञ्चत्वं जगदे राज्ञी तारापि न भविष्यति मातापित्रोर्विनाशेन सुग्रीवव्यसनेन च कुमारोऽप्यङ्गद तस्मात् धारयिष्यति जीवितं भर्त्यजेन तु शोकेन रिभिभूदावनौकसः शिरांस्यभिह नश्यन्ति तलेर्मुष्टिभिरेव च स्वान्तेनानुप्रदानेन मानेन च यशस्विना लालिता कपिराजेन प्राणां त्यजन्ति वानराः न वनेषु न शैलेषु न निरोधेषु वा पुनः पीडामनुभविष्यन्ति समेत्य कविकुञ्चराः सपुत्रधारा समात्याः भर्तृव्यसनपीडिताः शैलाग्रेभ्यः पतिष्यन्ति समेत्य विषमेषु च विषमुद्बन्धनं वापि प्रवेशं ज्वलनस्य वा उपवासमधोशस्त्रं प्रचरिष्यन्ति वानराः घोरमारोदनं मन्ये ददे मयि भविष्यति इक्ष्वाकुकुलनाशश्च नाशश्चैव वनौकसां सोऽहं नैव गमिष्यामि किष्किन्धां नगरीमिदः न हि शक्ष्याम्यहं द्रष्टुं सुग्रीवं मैथिलीं विना मय्यगच्छति चेहस्ते धर्मात्मानो महारथो आशयादौ धरिष्येते वानराश्च मनस्विनः अस्तादानो मुखादानो नियतो वृक्षमूलिकः वानप्रस्थो भविष्यामि हृद्दृष्ट्वा जनकात्मजाम् सागरनूपचे देशे बहुमूलफलोदये चिदां कृत्वा प्रवेक्ष्यामि समिद्धमरणे सुदम् उपविष्टस्य सम्यक् लिङ्गिनीं साधयिष्यतः शरीरं भक्षयिष्यन्ति वायसा स्वापदानि च इदं महर्षिभिर्दृष्टं निर्याणमिति मे मतिः अपसम्यक् प्रवेक्ष्यामि न चेत् पश्यामि जानकीं सुजातमूला सुभगा कीर्तिमाला यशस्विनी प्रभग्ना चिररात्रियं मम सीतामपश्यतः तापसो वा भविष्यामि नेदो वृक्षमूलिकः नेदप्रतिगमिष्यामि ताम दृष्ट्वा सितेक्षणां यदीदप्रतिगच्छामि सीतामनधिगम्यताम् अङ्गदा सहतैः सर्वैर्वानरैर्न भविष्यति विनाशे बहवो दोषा जीवन् प्राप्नोति भद्रकं तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवितसङ्गमः एवं बहुविधं दुःखं मनसा धारयन्मुहुः नाध्यगच्छत् तदा पारं शोकस्य कपिकुञ्चरः रावणं वा वदिष्यामि दशग्रीवं महाबलं रामपत्नी हृता येन प्रत्याचीर्णं भविष्यति अथवैनं समुच्छिप्य उपर्युपरि सागरं रामायोपहरिष्यामि पशुं पशुपतेरिव इति चिन्तां समापन्नः सीतामनधिगम्यताम् ध्यानशोकपरीतात्मा चिन्तयामास वानरः यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः सम्पादिवचना चापि रामं यद्यान्ययाम्यहम् अवश्यं राघवो भार्यां निर्दहे सर्ववानरान् इहैव नियताहारो वश्यामि नियतेन्द्रियः न मत्कृते विनश्येयुः सर्वे ते नरवानराः अशोकवनिता चेयं दृश्यते या महाद्रुमा इदामधिगमिष्यामि न ह्रियं
विचिता मया वसून् रुद्रां सदादित्या न अश्विनो मरुतोऽपि च नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः जित्वा दुराक्षसान् सर्वान् इक्ष्वाकुकुलनन्दिनीं सम्प्रदास्यामि रामाय यथा सिद्धिं तपस्विने स मुहूर्तमिव ध्यात्वा चिन्तावघ्रतिरेन्द्रियः उदतिष्ठन्महातेजा हनुमान् मारुतात्मजः नमोऽस्तु रामाय सलक्ष्मणाय दैवे च ससी जनकात्मजायै नमोऽस्तु रुद्रेन्द्र यमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः सतेभ्यस्तु नमस्कृत्य सुग्रीवाय समारुतिः दिश सर्वा समालोक्य शोकवनिकं प्रति स गत्वा मनसा पूर्वम् अशोकवनिकां शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः ध्रुवं दुरक्षो बहुला भविष्यति वनाकुला अशोकवनिका चिन्त्य सर्वसंस्कारसंस्कृता दक्षिणश्चादविहिता नूनं रक्षन्ति पादवान् भगवानपि सर्वात्मा नादिक्षोभं प्रवादि वै संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च सिद्धिं मे संविधास्यन्ति देवा सर्षिगणास्पृहा ब्रह्मा स्वयंभूर्भगवन् देवांशैव दिशन्तु मे सिद्धिमग्निश्च वायुश्च पुरुहूतश्च वज्रभूत् वरुणापाशहस्तश्च सोमादित्यो तथैव च अश्विनो च महात्मानो मरुदा सर्व एव च सिद्धिं सर्वाणि भूतानां च वय प्रभुः दास्यन्ति मम ये चान्ये ह्यदृष्ट्वा पथिषु गोचराः तदुन्नसं पाण्डुरदन्तमव्रणं श्रुतिस्मिदं पद्मपदाशलोचनं दृच्छेततार्यावदनं कदान्वहं प्रसन्नताराधिपतुल्यदर्शनं क्षुद्रेण पापेन नृशंसकर्मणा सुदारुणालङ्कृतवेषधारिणा बलाभिभूता ह्यपरा तपस्विनी कथं नु मे दृष्टिपदेद्य सा भवेत् इति श्रीमद्रामायणे सुन्दरकाण्डे त्रयोदशः सर्गः हरे राम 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 हरे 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 कृष्ण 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 हरे हरे सर्वं श्रीकृष्णार्पणमस्तु. ओं श्री महाविष्णुवे नमो नमः.